नमो नमः। अद्य दिने वयं सर्वे संस्कृतभाषायां वैद्यरोगिसम्भाषणं लघुचित्रिकायां रूपेण प्रस्तुतवन्तः। नमो नमः। भवत्याः नाम श्रेया अस्ति। किं पीडा अस्ति? मह्यम् उदरवेदना अस्ति। एषां दुर्बलता सुस्ति अपि अस्ति। किं भोजने सेवितवान्? अहं भोजने मांसाहारं सेवितवान्। श्रावणे मांसाहारम् अधिकं कः अवदत्? कृपया वेदस्य उपरि सीधा शयनं करोतु। मानसी बीपी धैर्यस्य। उपरितदर्शित परीक्षाविधि ये उत्तमं वैद्यस्य कर्तव्यमस्ति इति आयुर्वेदे उक्तमस्ति। दर्शन स्पर्शन प्रश्नैः परीक्षेत च रोगिणः। रोगिः प्रथमदृष्टिः दर्शनपरीक्षा अस्ति। आगमः सोपानः स्पर्शनपरीक्षा अस्ति इति नाडीपरीक्षणम् आदि अस्ति। प्रश्नपरीक्षा तृतीय सोपानः अस्ति। वैद्यः रुग्णाय प्रश्न पृच्छति। गंभीरं किमपि नस्ति, तस्य केवलम् अपचनम् अभवत्। वर्षा ऋतौ इत्यौ भविष्यति। भवत्या लघुभोजनस्य सेवनं कर्तव्यम्। वर्षा ऋतौ मांसाहारं वर्जतु। अस्मिन् दृश्ये वयं सद्वैद्यस्य गुणः दृष्टवन्तः इति दक्ष तीर्थार्थशास्त्रार्थो दृष्टकर्मा शुचिर्विशः। परन्तु मम मांसाहारः अति रोचते। भवान् आरोग्यमिच्छति, मिताहारं स्वीकरोतु, मांसाहारं त्यजतु। अहं तस्य आहारस्य पालनं करिष्यामि। अस्मिन् दृश्ये वयं रोगिः गुणः दृष्टवन्तः इति आद्यरोगी विषग्वशो ज्ञापकः स्तुतवान्। शीघ्रमेव स्वस्थं भविष्यसि। मानसी औषधैः साहाय्यं करिष्यामि। धन्यवादः वैद्य। एतानि औषधानि सन्ति, चिन्ता नास्तु, भवत्या सुस्वस्थं भविष्यति। अस्मिन् दृश्ये वयं परिचारकस्य गुणाः दृष्टवन्तः इति अनुरक्त शुचिर्दक्ष बुद्धिमानः परिचारकः।